क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तेभ्योऽर्थकारेभ्यश्च वो नमो कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः जगद्भ्यो धन्वगृद्धश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः श्वभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च दिगन्धाय च नमः कपर्दिने च व्यक्तकेदाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मेरुत्तमाय चेषमदे च नमो हस्ताय च वामनाय च नमो जगते च परिणीये च नमो वृद्धाय च संवृद्धने च नमो अग्रजाय च शीघ्रियाय च शीघ्राय च नमः पूर्ण्याय च वस्वन्याय च नमः स्नादस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः